हरि ओम। ॐ अपवित्रः पवित्रो वा यस्पुंपुणकाकिं स शुचिः। ॐ आसनमन्त्रस्य निरृषिः अनुष्टुप् ब्रह्मदेवता पृथिवी त्वया धृता लोका विष्णुना धृता तं धर पवित्रमासं कुरुत्र गया गंगा प्रवास कृष्ण एतानि पुण्यतीर्थानि देवस्नानकालभन्त। ॐ विष्णोर्विष्णोर्विष्णुः अद्य पुष्ये शुक्ले त्रयोदश्यां नूतनवर्षशोभदे रोहिण्यां वृषभे श्रीचन्द्रमसि गुरुवासरे धनुश्रीभास्करे चाद्य उरैः मण्डलान्तरा सिद्धेश्वर्यतिमान्यश्च सुमन्दिरे समागते मयि अत्र विश्वकल्याण हेतुश्च कृतपूजनम्। मध्योत्कल छत्तीस महाराष्ट्र गुर्जर राजस्थान उत्तर भागात् दक्षिण भागसहितं भारत विश्व जनानां मस्तु कल्याणमिति च नत्वाहं वसनावीनं कृष्टायुकालरूपिणं नमामि हृदि ममेष्टं कनकेश्वररूपिणं नत्वाहं नर्मदां गङ्गां यमुनां सिन्धुसहितं नमाम्यहं अत्र च कावेरीं गोदावरीं सरस्वतीं नमामि श्रीजगन्नाथं बुद्धेश्वरं नमाम्यहं नमामि नमामि च महामायं औरायी ऐश्वर्यपि पुनः नमामि सर्वऋषीन् च पितॄनपि सुमनसा नत्वाहं सिद्धिदात्रीं च नमामि गोधनमपि नमामि श्रीजगन्नाथं हरिहरं द्वितीयकं श्यामसुन्दरमपीव विश्वम्भरा तृतीयकं नमामि जयदासरथिनो नारायणं तथा नत्वाहं चतुर्थं चात्र ईशाना श्रीकरमाधवान् नमामि पञ्चमपितृञ्च स्मृत्वा धर्मापितरं कृष्णकैलासवैद्याञ्च गोपीवासु पितृपिता विघ्नेश्वरं नरसिंहं श्रीरामं भीमसेनदं षष्ठपितृस्वरूपं च नमामि पितृपुरुषं महालक्ष्मी सरस्वत्या चन्द्रमणिं च रेखया नीलाराः शशिताभि हेमलतां नमाम्यहं पितृकुलसमातॄणां पितृभिः श्रीहरिर्गतिः भरद्वाजीयगोत्रेण मातृकुलस्य सद्गतिः राधाचरणवैदेही वनमाली च मुक्तया श्रीगणेशमतिभ्यां च वैद्यसुवर्ण्यतिप्रिया भरतकृष्णभीमेश्च अर्जुनमधुत्रिलोचनः सुना पद्मावती कुन्तु शावासन्ती च चञ्चलः। जगन्नाथ सरस्वत्या ऋषिकेशो सुरमया रजनीकान्तपितॄणां वैकुण्ठे चिरवसतिः श्रीकृष्णमारुतिभ्यां च अङ्कितहेमन्तहिमतः श्रीरामराजकुमार वीरसिंहजयसिंहप्रियः सन्तोषानन्तराजेन्द्र हरिदयालमाधवः गोपालदीपसन्दीप सन्देश शिवमङ्गलः महेशाशोकसतीश कमलासन्तरक्षकः स्वदेश भिक्कुरमेश रञ्जिद्दिलीपविनयः गोरखनाथ सचिन् च किशोर अनिलललितः सात्विकमनोहराभ्यां च भूपेन्द्रश्च नारायणः राकेशलक्ष्मणोमेश नवघनोत्कलप्रियः सोमेन्द्र हरि ओमितीव लेकिन्मिलिनसुबलः सोमवेशगुरुगङ्गा कालिया सुखकारकः वेदान्तप्रियदुष्यन्ता आनन्दनिलेशसागरः रमेश शिवमसन्देश दोमना साधुजीप्रियाः भयाचि पाठनाथस्थो प्रगतिमतिधारकः आनन्दप्रभुसतीन। राजते बलवीरता। गोरे विजया जितेन्द्र दुर्गेशाधिपचरणः प्रकाशधर्मपत्नी च सुलोचना सुगृहिणी। अतोषाशिषपुत्राभ्या मारती रागिणी प्रियाः पुत्रबद्धु सपुत्र्याश्च अंसिका पियुप्रिया अंस्यपि येना जेयांसि रूपधारिणा मस्तु कल्याणममृतं। राजीवमिश्रभक्तोऽय सिद्धेश्वरीषु पूजकः क्षिप्रा अस्य धर्मपत्नी च शौर्यशिवीति सन्ततिः। करोतु सर्वदा माता अस्य परिवाररक्षणं। नववर्षस्य धारेय वर्षत्व आनन्दधारया विष्णुशिवस्वरूपेण हरिहरो विजयतां। सुशान्तमतिधार्यत्र लभताममृतगतिं। स्वागतं स्वागतमस्तु नववर्ष नवक्षणे नयतो दुर्दशा कदा पिबामस्तु मङ्गलं चिरं। पञ्चविंशतिदशेव षड्विंशदुर्दशास्तु न सर्वे सन्तु सुखिनोऽत्र निरामयाश्च सुस्थिराः। नववर्ष सुस्वागतम्। नमामि नववर्षं च कृष्टायुकलरूपिणं नत्वाहं गुरुरूपं च नमामि सुखवर्षणं। विन्दामि नहि वन्दीव पाश्चात्यधर्मरक्षिणं विश्वकल्याणकामीव काम्यहं सुखवर्षणं। वदन्ति ऋषयो प्राक्च त्रिकालादृशिचक्षुषा विधर्मिणोर्यथा कर्म फलोद्दिश्य भवेत्कृतिः। आर्षवचनमाधुर्यं मास्तु इति विकृतिर्मतिः। कर्षति अङ्गुलभासेय विना मातृपितृमतिं सुखाय जीवनधर्मो धार्यते जीवधारकी। सुखं च धर्मविरोधि नैवास्ति जीवने कदा। स्वागताय वयं कुर्म विश्वे ऐक्यभावमनसा। स्वागतमस्तु राष्ट्रेनु प्रभाते रविरश्मिना। गतायुर्पञ्चविंशेति षड्विंशे स्वागतं युवा। गायन्ति गौरववत्नरा चात्रवर्षानूतनं। तन्त्रेण तन्त्रितो तन्त्र मन्त्रेण मन्त्रमन्त्रितः। तावज्जन्त्रेण यन्त्रोऽयं यन्त्रितोऽस्ति च यन्त्रिकैः। नववर्षे नवमासे नवदिने दिवाकरे नायातु दुर्दशा काम्ये स्वागतमस्तु सरसम्। अथ स पुरुषसूक्तम्। ॐ सहस्रशीर्षा पुरुषा सहस्राख्य सहस्रपासा भूमिं विश्वतो वृत अत्यातिष्ठदशङ्गुलं पुरुष एवेदं सर्वं यदभूतं यच्च भव्यम् ऊतामृतत्वशेषान् यजनेनातिरोहोति एतावानस्य महिमा अतो जायंश्च पुरुष पादोष विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽमृतम् उदित्पुरुष पादोष्याहावत् पुनः ततो विश्वं व्याक्रम शासनाशने अभि। तस्मा विराडजायत विराजो अधिपुरुष स जातो अत्यरिच्यत् पश्चाद्भूमिमथो पुर यत्पुरुषेण हविषा देवा यज्ञमतन्नत वसन्तो अस्य आसीद् आज्यं ग्रीष्मम् इध्मं शरद्भिः तं यज्ञं वर्षि प्रोक्ष्यन् पुरुषं जातमग्रत तेन देवा यजन्त साध्या ऋषयश्च ये तस्माज्जज्ञा सर्वभूत संभृतं पृषदाजं पशुं तं च कृवायव्यं नारायण ग्राम्याश्च ये तस्माज्जज्ञा सर्वभूत रुचा समानी जगिरे सञ्जासि जगिरे तस्माज्जजो तस्माज्जायत तस्मादस्वा अजायन्त ये के चोभयदत गावो जगिरे तस्मात् तस्माज्जाता अजावय यत्पुरुषं व्यदधुकतिरः व्यकल्पयन्मुखं किमस्य को बाहु काऊरुपद उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पुरु तदस्य ददवैश्य पदभ्यं शूद्रो अजायत। चन्द्रमा मनसो जात चक्षुः अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्यम् आसीदन्तरिक्षं शिश्नोद्युसमवर्तत पदभ्यं भूमिर्दिशा श्रोता तथा लोकान् अकल्पयन्। सप्ताशासन् परिधय त्रिसप्ता समिधा कृता देवा यज्ञं तन्वान अबध्नन् पुरुषं पशुं यज्ञेन यमयजन्त देवा तानि धर्माणि प्रथमान्यासन् देहनाकं महिमन् सचन्त यत्र पूर्वे साध्या सन्ति देवाः। हरि ओम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमा कृपा प्रणिहितानि गतागतानि मालाधृतौर्मधुकरीव महोत्पलेय स्वामी श्रीसुसागरसम्भवाय विश्वामरेन्द्रपदवी ब्रह्मदानदैक्यम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशानिषीदतु मयि गणमीक्षणार्धमिन्देवरो दर्शोदरमिन्दिराय आमीलिताख्यमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरास्थितकनीनिकपद्मनेत्रं भूतिर्भवेन्मम भुजङ्गशयाङ्गनाय बाह्वन्तरे मधुजिता सुतकोस्तिवेद हारावलीव हरिनीलमयी विभाति कामाप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा भवतु मे कमलालयाय कालाम्बुदालिललितोरुलिकैठवाय धाराधरे स्फुरति जातरिजङ्गनेव मातु समस्तजगतां महनीयमूर् प्रभद्राणि मे भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्प्रभाव माङ्गल्यभाजमधुभाजनिमन्मनेन मज्जाभिमन्तरमीक्षणार्धं मन्दालसनगरालय कन्यकाय दद्यादयानुभवनो द्रविणं बुधार मस्मिन् किञ्चन विहङ्गशिशोविशाने दुष्कर्मघर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनम्बुवाह इष्टादिशिष्टमदयोऽपि जया जया दृष्ट्या त्रिविष्टपदं सुलभं लभन्ति दृष्टि प्रहुष्टकमलोदरदीप्तिरीष्ट पुष्टिं सुशिष्टमम पुष्करविष्टराय गिरिदेवगरुडासुन्दरीति सायकं शेखरवल्लभेति सृष्टिस्थितिप्रलकेलिसंस्थिताय तासे नमस्त्रिभुवनेकगुरुस्तरुणि श्रुतेन शुभकर्मफलः प्रसूति रते नमः गुणान्नवाय शक्ते नमः सद्वचनकेतनाय पुष्टे नमस्तु पुरुषोत्तमवल्लभाय नमस्तु नालिकनिवाननाय नमस्तु दुग्धजन्मभूति नमस्तु सोमामृतुराय नमस्तु नारायणवल्लभाय सम्पद्गतपरिणामि सम्प्रदानम सरोवराय तद्वनरुताहरणजतानि माम्यमात्रं यत्पदैकसमुपासनाविधिः सेवकसन्मानशिष्टं वरेर्विमले सरसिजनसुरद्भवतमसुन्दमलिशोभे भवति हरिवल्लभमनमित्रिभुवनपतिगृहमयं दिग्धशिवकनकुममुखावसुसुसु प्रातर्नमजगुन्दमशेष लोकाजना गुरुणममृतपत्नीं कमले कमले केवलभेदं करुणापुरतरङ्गिरपाणि अवलोकमयं किञ्चनानपदं पातमुकृतं जये स्तुवन्ति मयि त्रिभुवनरमां वणितवृद्रभजं भवन्ति ते भुविबुधवर्षे सुवर्णनिर्मितं त्रिशून्यजपणितं स्वकुबेरसंवत् इति श्रीमन्शङ्कराचार्यबिरजकणधरसुतं शङ्करशङ्करात्मने नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परं तस्मै श्रीगुरवे नमो नमः। ॐ गुरुदेवाय नमो नमः। ॐ आदिशङ्कराचार्याय नमो नमः। ॐ नमः गुरुदेवाय नमो नमः। हरि ओं महाविष्णुजलन्धरवातामकं नृसिंहं विषाणां भद्रं मृत्युर्मृत्युं नमामि। ॐ सप्तमुखनृसिंहेन सह सप्तमुख महालक्ष्मी नमस्ते। ॐ श्रीलक्ष्मीसिंहाभ्य नमो नमः। ॐ श्रीलक्ष्मीसिंहाभ्य नमो नमः। हरि ओं। ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसुमङ्गणनाथाय नमो नमः। ॐ श्रीगुरुचरणसरोजराजा निजमनमुकुर सुधारि वरणो रघुवर विमल हनुमते नमो हनुमते नमो हनुमते नमो नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव मृत्युमुक्षमानमानवदबुद्धीश्वराय नमो नवदबुद्धीश्वराय नमो नवदबुद्धीश्वराय ॐ नमो नवद केदारेश्वराय नमो नवद सोमेश्वराय नमो नवद नागेश्वराय ॐ नमो स्वराज्यस्तैश्वराय ओम नमः नर्मदा मंडलेश्वराय ओम नमः नर्मदा ओराई सिद्धेश्वरी पीठस्थैश्वराय नमो नमः। ओम नमः नर्मदा गंगाधराय हर गंगे हर गंगे हर गंगे। ओम नमः नर्मदा ओम नमः नर्मदा विश्वशांतिकारकाय नमो नमः। ओम नमः नर्मदा विश्वशांतिकारकाय नमो नववर्षे नवदिने नवगुरुवासरे भवतः शिवशंकरस्य प्रीत्यर्थे आशुतोषाय तोषार्थे मया अभिषेकं क्रियते। ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय। हरि ओम। ओम गंभीरं महाविष्णुर्वातामकं नृसिंहं शरणां भद्रं मृत्युं मृत्युं नमाम्यं नृसिंहाय नमो नमः। ओम नृसिंहाय नमो नमः। ओम नृसिंहाय नमो नमः। ओम नमः भगवते वासुदेवाय बालाजी नारायण नमो नमः। ओम नमः भगवते वासुदेवाय बालाजी नारायण नमो नमः। ओम नमः भगवते वासुदेवाय बालाजी नारायण नमो नमः। ओम रंगनामाय नमो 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 नमः। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमो नमः। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमो नमः। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमो नमः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। गायत्री देवी नमो नमः। ओम गंगे चैव गदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् कुरु कुरुत्र गया गंगा प्रवास प्रसन्न एतानि पुण्यतीर्थानि देवस्थानकर्म गंगाजी सप्तमातृका दिव्य नमो नमः। ओम गंगाजी सप्तमातृका दिव्य नमो नमः। हरि ओम। दुं दुर्गायै नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम ओरैस्थ सिद्धेश्वर्यै नमो नमः। ओम सिद्धेश्वर्यै नमो नमः। ओम सिद्धेश्वर्यै नमो नमः। ओम या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सर्वमङ्गलरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम महालक्ष्मी स्वरूपिणी कनकधाराय नमो नमः। ओम कनकधाराय नमो नमः। ओम कनकधाराय नमो नमः। ओम पावकान सरस्वती बाजी बाजनेवती यज्ञ विष्णु सरस्वती नमो नमः। या कुन्नेन्दु तुषारहारधवळा या शुभ्रा वस्त्रांगुता या वीणा वरदन्नमण्डितकरा या सुविता पद्मासना या ब्रह्माच्युत सुन्दरप्रभु सदा वन्दिता सा मां पातु सर्वभवति निःशेषजम्ब। ओम सरस्वती नमो नमः। ओम सरस्वती नमो नमः। ओम श्री सीतायै नमो नमः। ओम श्री सीतायै नमो नमः। ओम श्री सीतायै नमः। ओम रंगनाथायै नमो नमः। ओम रंगनाथायै नमो नमः। ओम रंगनाथायै नमो नमः। ओम गंभीरं महाविष्णु ज्वलन्तं नवतोमुखं नृसिंहं शरणां भद्रं मृत्युं मृत्युं नमामि। सप्तमुख्य नृसिंहेन सह सप्तमुख्या महालक्ष्मी नमस्ते। ओम श्री लक्ष्मीनृसिंहाभ्यां नमो नमः। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविधानगम्यं वन्दे विष्णुं भावहरं सर्वलोकैकनाथं। ओम नीलाचलनिवासं नित्याय परमात्मने बलभद्र सुभद्र जगन्नाथाय नमो नमः। ओम जगन्नाथाय नमो नमः। ओम जगन्नाथाय नमो नमः। ओम श्रीकृष्ण गोविंद हरे मुरारी श्रीनाथ नारायण वासुदेव। श्रीकृष्ण गोविंद हरे मुरारी श्रीनाथ नारायण वासुदेव। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। सर्वे भवन्तु। परस्य सुस्वपुण्यवलेन वैकुण्ठं गच्छन्तां श्रीगुरुचरणाय नमो नमः। श्रीहरिनारायण नमो नमः। ओम श्रीगुरुचरणाय ओम नमः। श्री महामाय श्रीपीठेश्वर पूज्यते संगजगदाहस्ते महालक्ष्मी नमस्ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमस्ते। ओम नमः महालक्ष्मी नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। गोविंद गोविंद हरे मुरारे हे नाथ नारायण नमो नमः। श्री गुरुचरणाभ्यं नमो नमस्ते। गरुडारूढे कोलासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते।